पञ्चमस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे अरमत यन्मूलः कर्मबन्धः पराभवः न नूनं मुक्तसङ्गानां तादृशानां द्विजर्षव गृहेषु अभिनिवेशोऽयं पुंसां भवितुमर्हति महतां खलु विप्रशे उत्तमश्लोकपादयोः छाया निर्वृतचित्तानां न कुटुम्बे स्पृहामदिः संशयोऽयं महान् ब्रह्मन् दारागारसुतादिषु सक्तस्य यत्सिद्धिरभूत् कृष्णे च मतिरच्युता। श्रीशुक उवाच बाढमुक्तं भगवद उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आवेशितचेतसो भागवद परमहंस दयितकथां किञ्चित् अन्तराय विहतां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ति यर्हि वा वः राजन् स राजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवयाञ्जसावगत परमार्थस तत्त्वो ब्रह्मसत्रेण दीक्षिष्यमाणो अवनितल परिपालनायां नाद प्रवरगुणगणैकान्तभाजनतया स्वपित्रो भामन्द्रितो भगवती वासुदेवैवाव्यवदान समाधियोगेन समावेशित सकलकारकक्रियाकलापो नैवाभ्यनन्दति यद्यपि तत् अप्रत्याम्नातव्यं तत् अधिकरण आत्मनो अन्यस्माद् असतोऽपि पराभवम् अन्वीक्षमाणः। अतः भगवान् आदिदेवयेधस्य गुणविसर्गस्य परिबृंहणानुध्यान व्यवस्थित सकल जगत् अभिप्राय आत्मयोनिः अखिल निगम निजगण परिवेष्टितः स्वभवनादे अवततार स तत्र तत्र गगनतल उडुपतिरिव विमानावलिभिः अनुपदम् अमर परिवृढैः अपि पूज्यमानः पतिपति च वरुतशः सिद्धगन्धर्वसाध्य चारणमुनिगणैः उपगीयमानो गन्धवादन द्रोणीम् अवभासयन्ने उपससर्प तत्र हवा एनं देवर्षिः हंसयानेन पितरं भगवन्तं हिरण्यगर्भम् उपलभमानः सहसैवोत्थायार्हणेन सह पिता पुत्राभ्याम् अवहिताञ्जलिः उपतस्ते भगवानपि भारत तदुपनीतार्हणः सूक्तवाक्येनातितरामुदितगुणगणावतार सुजयः प्रियव्रतम् आदिपुरुषस्तं सदयः सावलोक इति होवाच। श्रीभगवानुवाच निबोधतादेदं हृदं ब्रवीमि मा सूयितुं देवम् अर्हस्यप्रमेयं वयं भवस्ते तत एष महर्षिः वहाम सर्वे विवशा यस्य दिष्टं न तस्य कश्चित् तपसा विद्यया वा न योगवेदेन मनीषया वा नैवार्थधर्मैः परतस्वतो वा कृतं विहन्तुं तनुभृद्विभूयादे भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोगम् अव्यक्तदिष्टं जनताङ्गदत्ते यद्वाचितन्त्यां गुणकर्मधामभिः सुदुस्तरैर्वत्स वयं सुयोजिताः सर्वे वहामो बलिमीश्वराय प्रोतानसीव द्विपदे चतुष्पदः ईशाभिसृष्टं ह्यवनुत्महेङ्ग दुःखं सुखं वा गुणकर्मसङ्गादे आस्ताय तत्तत् यदयुङ्क्तनाथः चक्षुष्मदान्ता इव नीयमानाः मुक्तोऽपि तावदे बिभ्र्यात् स्वदेहम् आरब्धम् अश्नन् अभिमानशून्यः यथानुभूतं प्रतियात निद्रः किं त्वन्यदेहाय गुणान्न वृङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्यादे यदस्तास्ते सह षट्सपत्नः जितेन्द्रियस्यात्मरतेर्बुधस्य गृहाश्रमः किं नु करोत्यवद्यं
यषट्सपत्नान् विजिगीषमाणो गृहेषु निर्विश्य यतेत पूर्वम् अत्येति दुर्गाश्रित ऊर्जितारीन् क्षीणेषु कामं विचरेत् विपश्चित् त्वं त्वब्जनाभाङ्घ्रि सरोजकोश दुर्गाश्रितो निर्जितषट्सपत्नः भुङ्क्ष्वेह भोगान् पुरुषादिदिष्टान् विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतः त्रिभुवनगुरोः अनुशासनम् आत्मनो लघुतया वनत शिरोधरो बाढमिति स बहुमानम् उवाह। भगवानपि मनुना यदावद् उपकल्पितापचितिः प्रियव्रतनारदयोः अभिशमम् अभिसमीक्ष्यमाणयोः आत्मसमवस्थानम् अवाङ्मनसं क्षयम् अव्यवहृतं प्रवर्तयन् अगमत्। मनुरपि परेणैवं प्रतिसन्धितमनोरथः सुरशिवरानुमतेन आत्मजम् अखिलधरामण्डल स्थितिगुप्तया आस्थाप्य स्वयम् अतिविषम विषय विषजलाशयाशय उपरराम। इति हवावस जगदीपतिः ईश्वरेच्छया अधिनिवेशित कर्माधिकारो अखिल जगद्बन्धध्वंसन परानुभावस्य भगवद आदिपुरुषस्य अङ्घ्रियुगलानवरद ध्यानानुभावेन परिरन्दित कषायाशयो वदातोऽपि मानवर्धनो महतां महीतलम् अनुशशास। अथ च दुहितरं प्रजापतेः विश्वकर्मण उपयेमे बर्हिष्मतीं नाम तस्यामुहवाव आत्मजाने आत्मसमानशीलगुण कर्मरूपवीर्योदारान् दश भावयां बभूव कन्यां च यवीयसीम् ऊर्जस्वतीं नाम। आग्निद्र इद्मजिह्व यज्ञबाहु महावीर हिरण्यरेतो घृतपृष्ठ सवनमेधादिति वीदिहोत्र कवय इति सर्व एवाग्नि नामानः। एतेषां कविर्महावीरः सवन इति त्रयासन् ऊर्ध्वरेतसः त आत्मविद्ययाम् अर्भभावादि आरभ्य कृतपरिचयाः पारमहंस्यमेवाश्रमम् अभजन्ने। तस्मिन्नु हवा उपशमशीलाः परमर्षयः सकलजीवनिकाया वासस्य भगवतो वासुदेवस्य बीजानां शरणभूतस्य श्रीमच्चरणारविन्दाविरदस्मरणाविगलित परमभक्तियोगानुभावेन परिभावितान्तर्हृदयादिगते भगवति सर्वेषां भूतानाम् आत्मभूते प्रत्यगात्मन्येवात्मनः तादात्म्यम् अविशेषेण समीयुः। अन्यस्यामपि जायायां त्रयः पुत्रा आसन्ने उत्तमस्तामसोरैवद इति मन्वान्तरादिपदयः। एवम् उपशमायनेषु स्वतनेषु अध जगदीपतिः जगदीम् अर्बुदान्येकादश परिवत्सराणाम् अव्याहदाखिल पुरुषकारसार संवृतदोर्दण्डयुगला पीडितमौर्वी गुणस्तनिद विरमित धर्मप्रतिपक्षो वर्हिष्मत्याश्चानुदिनम् एदमान प्रमोद प्रसरण यौषिण्य व्रीडा प्रमुषित हासावलोक रुचिरक्ष्वेल्यादिभिः पराभूयमान विवेक इव अनवबुध्यमान इव महामना बुभुजे। यावत् अवभासयति सुरगिरिम् अनुपरिक्रामन् भगवान् आदित्यो वसुधातलम् अर्धेनैव प्रतपति अर्धेन वच्छादयति तदा हि भगवद् उपासनोपचितादिपुरुष प्रभावः तत् अनभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्त कृत्वः तरणिम् अनुपर्यक्रामते द्वितीय इव पतङ्गः। ये वा ऊह तत् रथचरणनेमिकृत परिकाताः ते सप्त सिन्धव आसन् यद एदकृताः सप्त भुवो द्वीपाः जम्बूप्लक्ष शाल्मली कुश क्रौञ्ज शाक पुष्कर संज्ञाः तेषां परिमाणं
पूर्वस्मात् उत्तरो यदा संख्यं द्विगुणमानेन बहिः समन्दद उपक्लिप्ताः क्षारोद इक्षुरसोद सुरोद घृतोद क्षीरोद दधिमण्डोद शुद्धोदाः सप्तजलदयः सप्तद्वीपपरिगा इवाभ्यन्तरद्वीपसमाना एकैकश्चेन यथानुपूर्वं सप्तस्वपि बहिर्द्वीपेषु पृथक् परिदा उपकल्पिताः तेषु जम्वादिषु बर्हिष्मतीपति अनुव्रधानात्मजान् आग्निद्र इत्मजिह्व यज्ञबाहो हिरण्यरेतो घृतपृष्ठमेधादिदि विदिहोत्र संज्ञाने यदा संख्येन एकैकस्मिन् एकमेवाधिपतिं विदधे दुहितरं चोर्जस्वदीं नाम उशनसे प्रायच्छदे यस्यामासीत् देवयानी नाम काव्यसुता नैवं विदः पुरुषकार उरुक्रमस्य पुंसां तदङ्घ्रिरजसा जितषड्गुणानां चित्रं विदूरविगदः सकृदा ददीद यन्नामधेयम् अधुना स जहादिबन्धम् स एवम् अपरिमितबलपराक्रम एकदादु देवर्षि चरणानुशयनानुपतित गुणविसर्गसंसर्गेण आनिर्वृद मिवात्मानं मन्यमान आत्मनिर्वेद इदमाह अहो असाध्वनुष्ठितं यत् अभिनिवेशितोऽहम् इन्द्रियैः अविद्यारचितविषमविषयान्धकूपे तत् अलम् अमुष्या वनिताया विनोदमृगं मां दिग्दिगिदि गर्हयाञ्चकार परदेवता प्रसादादिगद आत्मप्रत्यवमर्शेनानुप्रवृत्तेभ्यः पुत्रेभ्य इमां यथादायं विभज्य भुक्तभोगां च महिषीं मृतकमिव सह महाविभूतिम् अपहाय स्वयं निहितनिर्वेदो हृदि गृहीत हरिविहारानुभावो भगवतो नारदस्य पदवीं पुनरेवानुससार तस्य हवा एते श्लोकाः प्रियव्रतकृतं कर्म को नु कुर्याद् विनेश्वरं यो नेमि निम्नैः अकरोति छायां घ्नन् सप्तवारिधीन् भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः सीमा च भूतनिर्वृत्यै द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोगजं यश्चक्रि निरयौपम्यं पुरुषानुजनप्रियः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतविजये प्रथमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरु महाराज की जय। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे।